आर्तानां दुःखसिमने दीक्षितं प्रभुमव्ययम् अशेषजगदारं लक्ष्मीनारायणं भजे अपारकरुणां बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थम् लक्ष्मी नारायणं भजे भक्तानां वत्सलं भक्तिगम्या सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे चिदचित् चीद सर्वजन्तूनाम् आदारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे शङ्खचक्रधरं देवम् लोकनादं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे हस्तेन दक्षिणेन जम् अपयप्रथमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पटेत् लक्ष्मी लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति